सर्गः। एवं संचित अथ एकविंशः सर्गः। एवं संचिन्त्य विप्रेन्द्रो जगाम लघुविक्रमः। आख्यातुं तद् यथावृत्तं यमस्य सदनं प्रति। अपश्यत् स यमं तत्र देवमग्निपुरस्कृतं विधानमनुतिष्ठन्तं प्राणिनो यस्य यादृशम्। स तु दृष्ट्वा यमः प्राप्तं महर्षिं तत्र नारदम् अब्रवीत् सुखमासेन मर्घ्यमावेद्य धर्मतः। कच्चित् क्षेमं नु देवर्षे कच्चित् धर्मो न नश्यति। किमागमनकृत्यं ते देवगन्धर्वसेवितो। अब्रवीत्तु तदा वाक्यं नारदो भगवान् ऋषिः। श्रूयतामभिधास्यामि विधानं च विधीयताम्। एष नाम्ना दशग्रीवः पितृराजनिशाचरः उपयाति वशं नेतुं विक्रमैस्त्वां सुदुर्जयम्। एतेन कारणेनाहं त्वरितो ह्यागतः प्रभो। दण्डप्रहरणस्याद्य तव किं नु भविष्यति। एतस्मिन्नन्तरे दूरा दंशुमन्तमिवोदितं ददृशुर्दीप्तमायान्तं विमानं तस्य रक्षसः। तं देशं प्रभयातस्य पुष्पकस्य महाबलः कृत्वा भीतिमिरं सर्वं समीपमभ्यवर्तत। सोपश्यत् स महाबाहुर्दशग्रीवस्ततस्ततः प्राणिनः सुकृतं चैव भुञ्जानांश्चैव दुष्कृतम्। अपश्यन् सैनिकांश्चास्य यमस्यानुचरैः सह यमस्य पुरुषैरुग्रैर्घोररूपैर्भयानकैः ददर्श बध्यमानांश्च क्लिश्यमानांश्च देहिनः क्रोशतश्च महानादं तीव्रनिष्टन तत्परान्। कृमिभिर्भक्ष्यमाणांश्च सारमेयैश्च दारुणैः श्रोत्रायासकरा वाचो बदतश्च भयावहाः। सन्तार्यमाणान् वैतरणीं बहुशः शोणितोदकाम् बालुकासु च तप्तासु तप्यमानान् मुहुर्मुहुः। असिपत्रवने चैव विद्यमानान् धार्मिकान् रौरवे क्षारनद्यां च क्षुरधारासु चैव हि पानीयं याचमानांश्च तृषितान् क्षुधितानपि शवभूतान् कृशान् दीनान् विवर्णान् मुक्तमूर्धजान् मलपङ्कधरान् दीनान् रूक्षांश्च परिधावत। ददर्श रावणो मार्गे शतशोऽथ सहस्रशः। कांश्चिच्च गृहमुख्येषु गीतवादित्रनिस्वनैः प्रमोदमानान् द्राक्षीत् रावणः सुकृतैः स्वकैः। गोरसं गोप्रदातारो यन्नं चैवान्नदायिनः गृहाश्च गृहदातारः
स्वकर्म फलमश्नतः सुवर्णमणिमुक्ताभि प्रमदाभिरलङ्कृतान् धार्मिकान् परांस्तत्र दीप्यमानान् स्वतेजसा ददर्श स महाबाहु रावणो राक्षसाधिपः ततस्तान् विद्यमानांश्च कर्मभिर्दुष्कृतैः स्वकैः रावणो मोचयामास विक्रमेण बलात् बली प्राणिनो मोक्षितास्तेन दशग्रीवेण रक्षसा सुखमापुर्मुहूर्तं ते यतर्कितमचिन्तितम् प्रेतेषु मुच्यमानेषु राक्षसेन महीयसा प्रेतगोपाः सुसंक्रुद्धा राक्षसेन्द्रमभिद्रवन् ततो हलहला शब्दः सर्वदिग्भ्यः समुत्थितः धर्मराजस्य योधानां शूराणां सम्प्रधावताम् ते प्रासैः परिहैः शूलैर्मुसलैः शक्तितोमरैः पुष्पकं समदर्शन्त शूराः शतसहस्रशः तस्यासनानि प्रासादान् वेदिकास्तोरणानि च पुष्पकस्य बभञ्जुस्ते शीघ्रं मधुकरा इव देवनिष्ठानभूतं तद्विमानं पुष्पकं मृधे भज्यमानं तथैवासीदक्षयं ब्रह्मतेजसा असंख्यासु महत्यासीत् तस्य सेना महात्मनः शूराणामग्रयात्रीणां सहस्राणि शतानि च ततो वृक्षैश्च शैलैश्च प्रासादानां शतैस्तथा ततस्ते शचिवास्तस्य यथा कामं यथा बलम् अयुध्यन्त महावीराः स च राजा दशाननः ते तु शोणितदिग्धाङ्गाः सर्वशस्त्रसमाहताः अमात्या राक्षसेन्द्रस्य चक्रुरायोधनं महत् अन्योन्यं ते महाभागा जघ्नुः प्रहरणैर्भृशम् यमस्य च महाबाहो रावणस्य च मन्त्रिणः अमात्यांस्तांस्तु सन्त्यज्य यमयोधा महाबलाः तमेव चाभ्यधावन्त शूलवर्षैर्दशाननम् ततः शोणितदिग्धाङ्गः प्रहारैर्जर्जरीकृतः फुल्लाशोक इवाभाति पुष्पके राक्षसाधिपः स तु शूलगदाप्रासान् शक्तितोमरसायकान् मुसलानि शिलावृक्षान् मुमोचास्त्रबलात् बली तरूणां च शिलानां च शस्त्राणां चातिदारुणम् यमसैन्येषु तद्वर्षं पपात धरणीतले तांस्तु सर्वान् विनिर्भिद्य तदस्त्रमपहत्य च जघ्नुस्ते राक्षसं घोरमेकं शतसहस्रशः परिवार्य च तं सर्वे शैलं मेघोत्करा इव मिन्दिपालैश्च शूलैश्च निरुच्छ्वासमपोथयन् विमुक्तकवचः क्रुद्धः सिक्तः शोणितविश्रवैः ततः स पुष्पकं त्यक्त्वा
पृथिव्यामवतिष्ठत ततः स कार्मुकी वाणी समरे चाविवर्धत लब्धसंज्ञो मुहूर्तेन क्रुद्धस्तस्थौ यथान्तकः ततः पाशुपतं दिव्यमस्त्रं सन्धाय कार्मुके तिष्ठ तिष्ठेति तानुक्त्वा तच्चापं व्यपकर्षत आकर्णात् स विकृष्याथ चापमिन्द्रारिराहवे मुमोच तं शरं क्रुद्धस्त्रिपुरे शङ्करो यथा तस्य रूपं सरस्यासीत् सधूमज्ज्वालमण्डलं वनं दहिष्यतो घर्मे दावाग्नेरिव मूर्छतः ज्वालामाली सतुषरः क्रव्यादानुगतो रणे मुक्तो गुल्मान् द्रुमांश्चापि भस्म कृत्वा प्रधावति ते तस्य तेजसा दग्धाः सैन्या वैवश्वतस्य तु रणे तस्मिन् निपतिता माहेन्द्रा इव केतवः ततस्तु सचिवैः सार्धं राक्षसो भीमविक्रम ननाद सुमहानादं कंपयन्निव मेदिनीम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे एकविंशः सर्गः। अथ द्वाविंशः सर्गः। स तु तस्य महानादं श्रुत्वा वैवश्वतः प्रभुः शत्रुं विजयिनं मेने स्वबलस्य च संशयम् स हि योधान् हतान् मत्वा क्रोधसन्दक्तलोचना अब्रवीत् त्वरितः सूतं रथो मे उपनीयताम् तस्य सूतस्तदा दिव्यमुपस्थाप्य महारथम् स्थितः स च महातेजा अध्यारोहत तं रथम् प्रासमुद्गरहस्तश्च मृत्युस्तस्याग्रतः स्थितः येन संक्षिप्यते सर्वं त्रैलोक्यमिदमव्ययम् कालदण्डस्तु पार्श्वस्थो मूर्तिमानस्य चाभवत् यमप्रहरणं दिव्यं तेजसा ज्वलदग्निवत् तस्य पार्श्वेषु निश्छिद्राः कालपाशाः प्रतिष्ठिताः पावकस्पर्शसङ्काशः स्थितो मूर्तश्च मुद्गरः ततो लोकत्रयं क्षुब्धमकम्पन्त दिवौकसः कालं दृष्ट्वा तथा क्रुद्धं सर्वलोकभयावहम् ततस्त्वचोदयत्सूतस्तानश्वान् रुचिरप्रभान् प्रययौ भीमसन्नादो यत्र रक्षः पतिः स्थितः मुहूर्तेन यमं ते तु हया हरिहयोपमाः प्रापयन् मनसस्तुल्या यत्र तत् प्रस्तुतं रणम् दृष्ट्वा तथैव विकृतं रथं मृत्युसमन्वितं सचिवा राक्षसेन्द्रस्य सहसा विप्रदुद्रुवुः लघुसत्त्वतया ते नष्टसंज्ञा भयार्दिता नेहयोद्धुं समर्थाः स्म इत्युक्त्वा प्रययुर्दिशः स तु तं तादृशं दृष्ट्वा रथं लोकभयावहं नाक्षुभ्यत दशग्रीवो न चापि भयमाविशत्
स तु रावणमासाद्य व्यसृजच्छक्तितोमरान् यमो मर्माणि संक्रुद्धो रावणस्य न्यकृन्तत रावणस्तु ततः स्वस्थः शरवर्षं मुमोच तस्मिन् वैवस्वतरथे तोयवर्षमिवाम्बुधः ततो महाशक्तिशतैः पात्यमानैर्महोरसि नाशक्नोत् प्रतिकर्तुं स राक्षसः शल्यपीडितः एवं नानाप्रहरणैर्यमेनामित्रकर्षिणा सप्तरात्रं कृतः संख्ये विसंज्ञो विमुखो रिपुः तदासीत् तुमुलं युद्धं यमराक्षसयोर्द्वयोः जयमाकाङ्क्षतोर्वीर समरेष्वनुवर्तिनोः ततो देवाः सगन्धर्वाः सिद्धाश्च परमर्षयः प्रजापतिं पुरस्कृत्य समेतास्तदरणाजिरे संवर्त इव लोकानां युध्यतोरभवत्तदा राक्षसानां च मुख्यस्य प्रेतानामीश्वरस्य च राक्षसेन्द्रोऽपि विस्फार्य चापमिन्द्राशनिप्रभं निरन्तरमिवाकाशं कुर्वन् बाणांस्ततोऽसृजत् मृत्युं चतुर्भिर्विशिखैः सूतं सप्तभिरार्दयत् यमं शतसहस्रेण शीघ्रं मर्मस्वताडयत् ततः क्रुद्धस्य वदनात् यमस्य समजायत ज्वालामाली सनिश्वासः सधूमः कोपपावकः तदाश्चर्यमथो दृष्ट्वा देवदानवसन्निधौ प्रहर्षितौ सुसंरब्धौ मृत्युकालौ बभूवतुः ततो मृत्युः क्रुद्धतरो वैवस्वतमभाषत मुञ्च मां समरे यावद्धन्मीमं पापराक्षसम् नैषा रक्षो भवेदद्य मर्यादा हि निसर्गतः हिरण्यकशिपुः श्रीमान्नमुचिः शम्बरस्तथा निसन्दिर्धूमकेतुश्च बलिर्वैरोचनोऽपि च शम्भुर्दैत्यो महाराजो वृत्रो बाणस्तथैव च राजर्षयः शास्त्रविदो गन्धर्वाः समहोरगाः ऋषयः पन्नगा दैत्या यक्षाश्च यप्सरो गणाः युगान्तपरिवर्ते च पृथिवी समहार्णवा क्षयं नीता महाराज सपर्वतसरिद्रुमा एते चान्ये च बहवो बलवन्तो दुरासदाः विनिपन्ना मया दृष्टाः किमुतायं निशाचरः मुञ्च मां साधु धर्मज्ञ यावदेनं निहन्म्यहं न हि कश्चिन्मया दृष्टो बलवानपि जीवति बलं मम न खल्वेतन् मर्यादैषा निसर्गतः सदृष्टो न मया काल मुहूर्तमपि जीवति तस्यैवं वचनं श्रुत्वा धर्मराजः प्रतापवान् अब्रवीत् तत्र तं मृत्युं त्वं तिष्ठैनं निहन्म्यहम् ततः संरक्तनयनः क्रुद्धो वैवस्वतः प्रभुः कालदण्डमभोगं तु
तोलयामास पाणिना। यस्य पार्श्वेषु निहिताः कालपाशाः प्रतिष्ठिताः पावकाशनिशङ्काशो मुद्गरो मूर्तिमान् स्थितः। दर्शनादेव यः प्राणान् प्राणिनामपि कर्षति किं पुनः स्पृशमानस्य पात्यमानस्य वा पुनः। स ज्वाला परिवारस्तु निर्दहन्निव राक्षसं तेन स्पृष्टो बलवता महाप्रहरणो स्फुरत्। ततो विदुद्रुवुः सर्वे तस्मात्त्रस्तारणाजिरे सुराश्चक्षुभिताः सर्वे दृष्ट्वा दण्डोद्यतं यमम्। तस्मिन् प्रहर्तु कामे तु यमे दण्डेन रावणम् यमं पितामहः साक्षात् दर्शयित्वेदमब्रवीत्। वैवस्वत महाबाहो न खल्वमित विक्रम न हन्तव्यस्त्वयैतेन दण्डेनैष निशाचरः। वरः खलु मयैतस्मै दत्तस्त्रिदश पुङ्गव स त्वया नानृतः कार्यो यन्मया व्याहितं वचः। यो हि मामनृतं कुर्यात् देवो वा मानुषोऽपि वा त्रैलोक्यमनृतं तेन कृतं स्यान्नात्र संशयः। क्रुद्धेन विप्रमुक्तोऽयं निर्विशेषं प्रिया प्रिये प्रजाः संहरते रौद्रो लोकत्रय भयावहः। अमोघो ह्येष सर्वेषां प्राणिनाममितप्रभः कालदण्डो मया सृष्टः पूर्वं मृत्युपुरस्कृतः। तन्न खल्वेषते सौम्य पात्यो रावणमूर्धनि नैह्यस्मिन् पतिते कश्चिन्मुहूर्तमपि जीवति। यदि ह्यस्मिन् निपतिते न म्रियेतैष राक्षसः म्रियते वा दशग्रीवस्तदाप्युभयतो नृतम्। तन्निवर्तय लङ्केशात् दण्डमेतं समुद्यतं सत्यं च मां कुरुष्वाद्य लोकांस्त्वं यद्यवेक्षसे। एवमुक्तस्तु धर्मात्मा प्रत्युवाच यमस्तदा एष व्यावर्तितो दण्डः प्रभविष्णुर्हि नो भवान्। किं त्विदानीं मया शक्यं कर्तुं रणगतेन हि न मया यद्ययं शक्यो हन्तुं वरपुरस्कृतः। एष तस्मात् प्रणश्यामि दर्शनादस्य रक्षसः इत्युक्त्वा सरथः साश्वस्तत्रैवान्तरधीयत। दशग्रीवस्तु तं जित्वा नाम विश्राव्य चात्मनः आरुह्य पुष्पकं भूयो निष्क्रान्तो यमसादनात्। स तु वैवस्वतो देवैः सह ब्रह्म पुरोगमैः जगाम त्रिदिवं हृष्टो नारदश्च महामुनिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 12 सर्गः। अथ 13 सर्गः। ततो जित्वा दशग्रीवो यमं 13 पुङ्गवम् रावणस्तु रणश्लाघी स्वसहायान् ददर्शः। ततो रुधिरसिक्ताङ्गं प्रहारैर्जर्जरीकृतं
रावणं राक्षसा दृष्ट्वा विस्मयं समुपागमन् जयेन वर्धयित्वा च मारीच प्रमुखास्ततः पुष्पकं भेजिरे सर्वे सान्विता रावणेन तु ततो रसातलं रक्षः प्रविष्टः पयसां निधिम् दैत्योरगगणाध्युष्टं वरुणेन सुरक्षितम् स तु भोगवतीं गत्वा पुरीं वासुकिपालिताम् कृत्वा नागान् वशे हृष्टो ययौ मणिमयीं पुरीम् निवातकवचास्तत्र दैत्या लब्धवराभसन् राक्षसस्तान् समागम्य युद्धाय समुपाह्वयत् ते तु सर्वे सुविक्रान्ता दैतेया बलशालिनः नानाप्रहरणास्तत्र प्रहृष्टा युद्धदुर्मदाः शूलैस्त्रिशूलैः कुलिशैः पट्टिशासि परश्वधैः अन्योन्यं बिभिदुः क्रुद्धा राक्षसा दानवास्तथा तेषां तु युध्यमानानां साग्रः संवत्सरो गतः न चान्यतरतस्तत्र विजयो वा क्षयोऽपि वा ततः पितामहस्तत्र त्रैलोक्यगतिरव्ययः आजगाम द्रुतं देवो विमानवरमास्थितः निवातकवचानां तु निवार्य रणकर्म तत् वृद्धः पितामहो वाक्यमुवाच विदितार्थवत् नैहयं रावणो युद्धे शक्यो जेतुं सुरासुरैः न भवन्तः क्षयं नेतुमपि सामरदानवैः राक्षसस्य सखित्वं च भवद्भिः सह रोचते अविभक्ताश्च सर्वार्थाः सुहृदां नात्र संशयः ततोऽग्निसाक्षिकं सख्यं कृतवांस्तत्र रावणः निवातकवचैः सार्धं प्रीतिमान् अभवत्तदा अर्चितैस्तैर्यथा न्यायं संवत्सरमथोषितः स्वपुरान्निर्विशेषं च प्रियं प्राप्तो दशाननः तत्रोपधार्य मायानां शतमेकं समाप्तवान् सलिलेन्द्रपुरान्वेषी भ्रमति स्म रसातलम् ततोष्मनगरं नाम कालकेयैरधिष्ठितं गत्वा तु कालकेयांश्च हत्वा तत्र बलोत्कटान् शूर्पणख्याश्च भर्तारमसिना प्राचिनत्तदा श्यालं च बलवन्तं च विद्युज्जिह्वं बलोत्कटम् जिह्वया संलिहन्तं च राक्षसं समरे तदा तं विजित्य मुहूर्तेन जग्ने दैत्यांश्चतुश्शतम् ततः पाण्डुरमेघाभं कैलासमिव भास्वरं वरुणस्यालयं दिव्यमपश्यत् राक्षसाधिपः क्षरन्तीं च पयस्तत्र सुरभिं गामवस्थितां यस्याः पयोभिनिष्पन्दात् क्षीरोदो नाम सागरः ददर्श रावणस्तत्र गोवृषेन्द्रवरारणिं यस्माच्चन्द्रः प्रभवति शीतरश्मिर्निशाकरः यं समाश्रित्य जीवन्ति
फेनपाः परमर्षयः अमृतं यत्र चोत्पन्नं स्वधा च स्वधभोजिनाम् यां ब्रुवन्ति नरा लोके सुरभिं नाम नामतः प्रदक्षिणं तु तां कृत्वा रावणः परमाद्भुताम् प्रविवेश महाघोरं गुप्तं बहुविधैर्बलैः ततो धाराशताकीर्णं शारदाभ्रनिभं तदा नित्यं प्रहृष्टं ददृशे वरुणस्य गृहोत्तमम् ततो हत्वा बलाध्यक्षान् समरेतैश्च ताडितः अब्रवीच्च ततो योधान् राजा शीघ्रं निवेद्यताम् युद्धार्थी रावणः प्राप्तस्तस्य युद्धं प्रदीयताम् बदवान भयं तेऽस्ति निर्जितोऽस्मीति साञ्जलिः एतस्मिन्नन्तरे क्रुद्धा वरुणस्य महात्मनः पुत्राः पौत्राश्च निष्क्रामन् गौश्च पुष्कर एव च ते तु तत्र गुणोपेता बलैः परिवृताः स्वकैः युक्त्वा रथान् कामगमानुद्यद्भास्करवर्चसः ततो युद्धं समभवत् दारुणं रोमहर्षणं सलिलेन्द्रस्य पुत्राणां रावणस्य च धीमतः अमात्यैश्च महावीर्यैर्दशग्रीवस्य रक्षसः दारुणं तद्बलं सर्वं क्षणेन विनिपातितम् समीक्ष्य स्वबलं संख्ये वरुणस्य सुतास्तदा अर्दिताः शरजालेन निवृत्ता रणकर्मणाः महीतलगतास्ते तु रावणं दृश्यपुष्पके आकाशमाशु बिविशुः स्यन्दनैः शीघ्रगामिभिः महदासीत् ततस्तेषां तुल्यं स्थानमवाप्य तत् आकाशयुद्धं तुमुलं देवदानवयोरिव ततस्ते रावणं युद्धे शरैः पावकसन्निभैः विमुखीकृत्य संहृष्टा विनेदुर्विविधान् रवान् ततो महोदरः क्रुद्धो राजानं वीक्ष्य धर्षितं त्यक्त्वा मृत्युभयं वीरो युद्धाकाङ्क्षी व्यलोकयत् तेन ते वारुणा युद्धे कामगाः पवनोपमाः महोदरेण गदया हयास्ते प्रययुः क्षितिम् तेषां वरुणसूनूनां हत्वा योधान् हयांश्च तान् मुमोचाशु महानादं विरथान् प्रेक्ष्यतान् स्थितान् ते तु तेषां रथाः साश्वाः सहसारथिभिर्वरैः महोदरेण निहताः पतिताः पृथिवीतले ते तु त्यक्त्वा रथान् पुत्रा वरुणस्य महात्मनः आकाशे विष्ठिताः शूराः स्वप्रभावान्न बिभ्यथुः धनूंषि कृत्वा सज्जानि विनिर्भिद्य महोदरं रावणं समरे क्रुद्धाः सहिताः समवारयन् सायकैश्चापबिभ्रष्टैर्वज्रकल्पैः सुदारुणैः धारयन्ति स्म संक्रुद्धा मेघा इव महागिरिम् ततः
क्रुद्धो दशग्रीवः कालाग्निरिव मूर्छितः शरवर्षं महाघोरं तेषां मर्मस्वपातयत् मुसलानि विचित्राणि ततो भल्लशतानि च पट्टिशांश्चैव शक्तिश्च शतघ्निर्महतीरपि पातयामास दुर्धर्षस्तेषामुपरि विष्ठितः अपविद्धास्तु ते वीरा विनिष्पेतुः पदातयः ततस्तेनैव सहसा सीदन्ति स्म पदातिनः महापङ्कमिवासाद्य कुञ्जराः षष्ठिहायनाः सीदमानान् सुतान् दृष्ट्वा व्यूहलान् स महाबलः ननाद रावणो हर्षान् महानम्बुधरो यथा ततो रक्षो महानादान् मुक्त्वा हन्ति स्म वारुणान् नानाप्रहरणोपेतैर्धारापातैरिवाम्बुदः ततस्ते विमुखाः सर्वे पतिता धरणीतले रणात् स्वपुरुषैः शीघ्रं गृहाण्येव प्रवेशिताः तान् ब्रवीत् ततो रक्षो वरुणाय निवेद्यताम् रावणं त्वब्रवीन्मन्त्री प्रहासो नाम वारुणः गतः खलु महाराजो ब्रह्मलोकं जलेश्वरः गान्धर्वं वरुणः श्रोतुम् यं त्वमाह्वयसे युधि तत्किं तव यथा वीर परिश्रम्य गते नृपे ये तु सन्निहिता वीराः कुमारास्ते पराजिताः राक्षसेन्द्रस्तु तच्छ्रुत्वा नाम विश्राव्य चात्मनः हर्षान्नादं विमुञ्चन् वै निष्क्रान्तो वरुणालयात् आगतस्तु पथायेन तेनैव विनिवृत्य सः लङ्कामभिमुखो रक्षो नभस्थलगतो ययौ। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे त्रयोविंशः सर्गः। अथ चतुर्विंशः सर्गः। निवर्तमानः संहृष्टो रावणः स दुरात्मवान् जर्हे पथि नरेन्द्रर्षिर् देवदानवकन्यकाः दर्शनीयां हि यां रक्षः कन्यां स्त्रीं वाथ पश्यति हत्वा बन्धुजनं तस्या विमाने तां रुरोधसः। एवं पन्नगकन्याश्च राक्षसासुरमानुषीः यक्षदानवकन्याश्च विमाने सोऽध्यरोपयत् ताहि सर्वाः समं दुःखान् मुमुचुर्बाष्पजं जलम् तुल्यमग्न्यर्चिषा तत्र शोकाग्निभयसम्भवम्। ताभिः सर्वानवद्याभिर्नदीभिरिव सागरः आपूरितं विमानं तद् भयशोकाशिवाश्रुभिः। नागगन्धर्वकन्याश्च महर्षितनयाश्च याः दैत्यदानवकन्याश्च विमाने शतशो रुदन्। दीर्घकेश्यः सुचार्वण्यः पूर्णचन्द्रनिभाननाः पीनस्तनतटा मध्ये वज्रे वेदि समप्रभा।
प्रभाः रथकूवरसङ्काशैः श्रोणिदेशैर्मनोहराः स्त्रियः सुराङ्गना प्रख्या निष्टप्त कनकप्रभाः शोकदुःखभयत्रस्ता बिह्वलाश्च सुमध्यमाः तासां निःश्वासवातेन सर्वतः सम्प्रदीपितम् अग्निहोत्रमिवाभाति सन्निरुद्धाग्निपुष्पकम् दशग्रीववशं प्राप्तास्तास्तु शोकाकुलाः स्त्रियः दीनवक्त्रे क्षणाः श्यामा मृग्यः सिंहवशा इव काचिच्चिन्तयति तत्र किं नु मां भक्षयिष्यति काचिद्दध्यौ सुदुःखार्ता अपि मां मारयेदयम् इति मात्रीः पितॄन् स्मृत्वा भर्तॄन् भ्रातॄंस्तथैव च दुःखशोकसमाविष्टा विलेपुः सहिताः स्त्रियः कथं नु खलु मे पुत्रो भविष्यति मया विना कथं माता कथं भ्राता निमग्नाः शोकसागरे हा कथं नु करिष्यामि भर्तुस्तस्मादहं विना मृत्यो प्रसादयामि त्वां नय मां दुःखभागिनीं किं नु तद्दुष्कृतं कर्म पुरा देहान्तरे कृतम् एवं स्म दुःखिताः सर्वा पतिताः शोकसागरे न खल्विदानीं पश्यामो दुःखस्यास्यान्तमात्मनः अहो धिङ्मानुषं लोकं नास्ति खल्वधमः परः यद्दुर्बला बलवता भर्तारो रावणेन नः सूर्येणोदयता काले नक्षत्राणि वनाशिताः अहो सुबलवद्रक्षो बधोपायेषु रज्यते अहो दुर्वृत्तमास्थाय नात्मानं वै जुगुप्सते सर्वथा सदृशस्तावत् विक्रमोऽस्य दुरात्मनः इदं त्वसदृशं कर्म परदाराभिमर्शनं यस्मादेश परक्यासु रमते राक्षसाधमः तस्माद्वै स्त्रीकृतेनैव वधं प्राप्स्यति दुर्मतिः सतीभिर्वरनारीभिरेवं वाक्येऽभ्युदीरिते नेदुर्दुन्धवयः खस्थाः पुष्पवृष्टिः पपात च शप्तः स्त्रीभिः सतु समम् हतौजा इव निष्प्रभः पतिव्रताभिः साध्वीभिर्बभूव विमना इव एवं विलपितं तासां शृण्वन् राक्षसपुङ्गवः प्रविवेश पुरीं लङ्कां पूज्यमानो निशाचरैः एतस्मिन्नन्तरे घोरा राक्षसी कामरूपिणी सहसा पतिता भूमौ भगिनी रावणस्य सा तां स्वसारं समुत्थाप्य रावणः परिसान्त्वयन् अब्रवीत् किमिदं भद्रे वक्तुकामासि मां द्रुतम् सा बाष्पपरिरुद्धाक्षी रक्ताक्षी वाक्यमब्रवीत् कृतास्मि विधवा राजन्स्त्वया बलवता बलात् एते राजन्स्त्वया वीर्यात् दैत्या विनिहता रणे
कालकेया इति ख्याताः सहस्राणि चतुर्दश प्राणेभ्योऽपि गरीयान्मे तत्र भर्ता महाबलः सोऽपि त्वया हतस्तात रिपुणा भ्रातृगन्धिना त्वयास्मि निहता राजन् स्वयमेव हि बन्धुना राजन् वैधव्यशब्दं च भोक्ष्यामि त्वत्कृतं ह्यहम् ननु नाम त्वया रक्ष्यो जामाता समरेष्वपि स त्वया निहतो युद्धे स्वयमेव न लज्जसे एवमुक्तो दशग्रीवो भगिन्या क्रोशमानया अब्रवीत् सान्त्वयित्वा ताम् सामपूर्वमिदं वचः अलं वत्से रुदित्वा ते न भेतव्यं च सर्वशः दानमानप्रसादैस्त्वां तोषयिष्यामि यत्नतः युद्धप्रमत्तोऽव्याक्षिप्तो जयाकाङ्क्षी क्षिपञ्शरान् नाहमज्ञाशिषं युध्यन् स्वान् परान् वापि संयुगे जामातरं न जाने स्म प्रहरन् युद्धदुर्मदः तेनासौ निहतः सङ्घे मया भर्ता तव स्वसः अस्मिन् काले तु तत्प्राप्तं तत्करिष्यामि ते हितम् भ्रातुरैश्वर्ययुक्तस्य खरस्य वसपार्श्वतः चतुर्दशानां भ्राता ते सहस्राणां भविष्यति प्रभु प्रयाणे दाने च राक्षसानां महाबलः तत्र मातृष्वसे यस्ते भ्रातायं वै खरः प्रभुः भविष्यति तवादेशं सदा कुर्वन् निशाचरः शीघ्रं गच्छत्वयं वीरो दण्डकान् परिरक्षितुम् दूषणोऽस्य बलाध्यक्षो भविष्यति महाबलः तत्र ते वचनं शूरः करिष्यति सदा खरः रक्षसां कामरूपाणां प्रभुरेष भविष्यति एवमुक्त्वा दशग्रीवः सैन्यमस्यादिदेशः चतुर्दशसहस्राणि रक्षसां वीर्यशालिनां शतैः परिवृतः सर्वैर्राक्षसैर्घोरदर्शनैः आगच्छत खरः शीघ्रं दण्डकानकुतो भयः स तत्र कारयामास राज्यं निहतकण्टकम् सा च शूर्पणखा तत्र न्यवसत् दण्डके वने। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 24 सर्गः। अथ 25 सर्गः। स तु दत्त्वा दशग्रीवो बलं घोरं खरस्य तत् भगिनीं स समाश्वास्य हृष्टः स्वस्थतरोऽभवत्। ततो निकुम्भिला नाम लङ्कोपवनमुत्तमम् तद्राक्षसेन्द्रो बलवान् प्रविवेश सहानुगः। ततो यूपशताकीर्णं सौम्य चैत्योपशोभितं ददर्श विष्ठितं यज्ञं श्रिया सम्प्रज्वलन्निव। ततः कृष्णाजिनधरं कमण्डलुशिखाध्वजं ददर्श स्वसुतं तत्र मेघनादं भयावहम्। तं
लङ्केशः परिष्वज्याथ बाहुभिः अब्रवीत् किमिदं वत्स वर्तसे ब्रूहि तत्त्वतः उशना त्वब्रवीत् तत्र यज्ञसम्पत्समृद्धये रावणं राक्षसश्रेष्ठं द्विजश्रेष्ठो महातपः अहमाख्यामि ते राजन् श्रूयतां सर्वमेव तत् यज्ञास्ते सप्तपुत्रेण प्राप्तास्ते बहुविस्तराः अग्निष्टोमोऽश्वमेधश्च यज्ञो बहुसुवर्णकः राजसूयस्तथा यज्ञो गोमेधो वैष्णवस्तथा माहेश्वरे प्रवृत्ते तु यज्ञे पुंभी सुदुर्लभे वरांस्ते लब्धवान् पुत्रः साक्षात् पशुपतेरिह कामगं स्यन्दनं दिव्य मन्तरिक्षचरं ध्रुवं मायां च तामसीं नाम यया सम्पद्यते तमः एतया किल संग्रामे मायया राक्षसेश्वर प्रयुक्तया गतिः शक्या नहि ज्ञातुं सुरासुरैः अक्षया विशुधी बाणैश्चापं चापि सुदुर्जयम् अस्त्रं च बलवद्राजन् शत्रुविध्वंसनं रणे एतान् सर्वान् वरान् लब्ध्वा पुत्रस्तेयं दशानन अद्य यज्ञसमाप्तौ च त्वां दिदृक्षं स्थितोऽयम् ततो ब्रवीत् दशग्रीव नाशोभनमिदं कृतम् पूजिताः शत्रवो यस्मात् द्रव्यैरिन्द्रपुरोगमाः एहीदानीं कृतं यद्धि सुकृतं तन्न संशयः आगच्छ सौम्य गच्छामः स्वमेव भवनं प्रति ततो गत्वा दशग्रीवः सपुत्रः स विभीषणः स्त्रियोऽवतारयामास सर्वास्ता बाष्पगद्गदाः लक्षिण्यो रत्नभूताश्च देवदानवरक्षसाम् तस्य तासु मतिं ज्ञात्वा धर्मात्मा वाक्यमब्रवीत् ईदृशैस्त्वं समाचारैर्यशोऽर्थकुलनाशनैः दर्शनं प्राणिनां ज्ञात्वा स्वमतेन विचेष्टसे ज्ञातींस्तान् दर्शयित्वेमास्त्वया नीता वराङ्गनाः त्वामतिक्रम्य मधुना राजन् कुम्भीनसी हृता रावणस्त्वब्रवीत् वाक्यं नावगच्छामि किं त्विदम् कोऽयं यस्तुस्त्वया ख्यातो मधुरित्येव नामतः विभीषणस्तु संक्रुद्धो भ्रातरं वाक्यमब्रवीत् श्रूयतामस्य पापस्य कर्मणः फलमागतम् मातामहस्य योऽस्माकं ज्येष्ठो भ्राता सुमालिनः माल्यवानिति विख्यातो वृद्धः प्राज्ञो निशाचरः पिता ज्येष्ठो जनन्यानो यस्माकं चार्यकोऽभवत् तस्य कुम्भीनसी नाम दुहितुर्दुहिताभवत् मातृष्वसुरथास्माकं सा च कन्या नलोद्भवा भवत्यस्माकमेवैषा भ्रातॄणां धर्मतः स्वसा सा हृता मधुना राजन् राक्षसानां
राक्षसेन बलीयसा यज्ञप्रवृत्ते पुत्रे तु मयि चान्तर्जलोषिते कुम्भकर्णो महाराज निद्रामनुभवत्यथ निहत्य राक्षसश्रेष्ठा नमात्यानिह सम्मतान् दर्शयित्वा हृता साधु गुप्ताप्यन्तःपुरे तव श्रुत्वापि तन्महाराज क्षान्तमेव हतो न सः यस्मादवश्यं दातव्या कन्या भर्त्रे हि भ्रातृभिः तदेतत्कर्मणो यस्य फलं पापस्य दुर्मतेः अस्मिन्नेवाभिसम्प्राप्तं लोके विदितमस्तु ते विभीषणवचः श्रुत्वा राक्षसेन्द्रः स रावणः दौरात्म्येनात्मनोद्भूत स्तप्ताम्भा इव सागरः ततो ब्रवीद्दशग्रीवः क्रुद्धः संरक्तलोचनः कल्प्यतां मे रथः शीघ्रं शूराः सज्जीभवन्तु नः भ्राता मे कुम्भकर्णश्च ये च मुख्या निशाचराः वाहनान्यधिरोहन्तु नानाप्रहरणायुधाः अद्य तं समरे हत्वा मधुं रावणनिर्भयम् सुरलोकं गमिष्यामि युद्धाकाङ्क्षी सुहृद्वृतः अक्षौहिणी सहस्राणि चत्वारि यज्ञानि रक्षसाम् नानाप्रहरणान्याशु निर्ययुर्युद्धकाङ्क्षिणाम् इन्द्रजित्त्वग्रतः सैन्यात् सैनिकान् परिगृह्य च जगाम रावणो मध्ये कुम्भकर्णश्च पृष्ठतः विभीषणश्च धर्मात्मा लङ्कायां धर्ममाचरन् शेषाः सर्वे महाभागा ययुर्मधुपुरं प्रति खरैरुष्ट्रैर्हयैर्दीप्तैः शिंशुमारैर्महोरगैः राक्षसाः प्रययुः सर्वे कृत्वाकाशं निरन्तरम् दैत्याश्च शतशस्तत्र कृतवैराश्च दैवतैः रावणं प्रेक्ष्य गच्छन्त मन्वगच्छन् हि पृष्ठतः स तु गत्वा मधुपुरं प्रविश्य च दशाननः न ददर्श मधुं तत्र भगिनीं तत्र दृष्टवान् सा च प्रौहाञ्जलिर्भूत्वा शिरसा चरणौ गता तस्य राक्षसराजस्य त्रस्ता कुम्भीनसी तदा तां समुत्थापयामास न भेतव्यमिति ब्रुवन् रावणो राक्षसश्रेष्ठः किं चापि करवाणि ते साब्रवीद् यदि मे राजन् प्रसन्नस्त्वं महाभुज भर्तारं न ममेहाद्य हन्तुमर्हसि मानद न हीदृशं भयं किञ्चित् कुलस्त्रीणामिहोच्यते भयानामपि सर्वेषां वैधव्यं व्यसनं महत् सत्यवाग्भव राजेन्द्र मामवेक्षस्व याचतीम् त्वयाप्युक्तं महाराज न भेतव्यमिति स्वयं रावणस्त्वब्रवीद् धृष्टः स्वसारं तत्र संस्थिताम् क्व चासौ तव भर्ता वै मम शीघ्रं निवेद्यताम् सह तेन गमिष्यामि सुरलोकं जयाय हि
तव कारुण्य सौहार्दान्निवृत्तोऽस्मि मधोर्वधात् इत्युक्ता सा समुत्थाप्य प्रसुप्तं तं निशाचरम् अब्रवीत् सम्प्रहृष्टेव राक्षसी सा पतिं वचः एष प्राप्तो दशग्रीवो मम भ्राता महाबलः सुरलोकजयाकाङ्क्षी साहाय्ये त्वां वृणोति च तदस्य त्वं सहायार्थं स बन्धुर्गच्छ राक्षस स्निग्धस्य भजमानस्य युक्तमर्थाय कल्पितुं तस्यास्तद्वचनं श्रुत्वा तथेत्याह मधुर्वचः ददर्श राक्षसश्रेष्ठं यथा न्यायमुपेत्य सः पूजयामास धर्मेण रावणं राक्षसाधिपम् प्राप्य पूजां दशग्रीवो मधुभेश्मनिवीर्यवान् तत्र चैकां निशामुष्य गमनायोपचक्रमे ततः कैलासमासाद्य शैलं वैश्रवणालयम् राक्षसेन्द्रो महेन्द्रावः सेनामुपनिवेशयत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 25 सर्गः।